ध्यानं योस्मान स्वस्तिपदे दुर्गा विश्वाः पूष्यपदे बहुरान दुर्गे भवादो आगतनयानि संयो विश्वानिनो दुर्गः जातवेदसन्दं जनावान् धृतां च परिधे अग्ने त्रिवन्दनाघ्नानोऽस्माकं भोज्यविदाः तनूनाः प्रदनं ददा सहमानमुक्तः परिषदति दुर्गान् विश्वाख्यामध्येव अधिदुर्गां यज्ञप्रत्नोषिकमेभ्यो अध्वरेस्तराः यत्तदं स्वाङ्ख्याग्नेतमवन्तु प्रयस्व स्वभ्यञ्जा शोभनमादित्य गोविन्दस्तमैषोमशिक्तं तवेन्द्रविष्णोरसन्दरे मनागस्य पृष्ठमविशो उदानो वैष्णवीं लोकहिमादयन्तां साध्याजनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयातु कङ्कणमाङ्गल्यदेवतायै नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि शुद्धोदकस्नानं समर्पयामि गन्धो चन्दद्धारां गृहादृशान्त्यविष्टाङ्ग्रीशनेः ईश्वरेकं सार्वभूतानां कामिभोपद्वहे श्रियो श्रीगन्धं चन्दनोर्दिव्यं कर्पूरेण सुगन्धितो विलेपनं सर्वश्रेष्ठं वरेद्यर्थं प्रतिगृह्यता पुष्पं माजने देवराय धूर्वारोहं तु विष्पनेः हलाश्च पुण्डरीकानि समुद्रस्य गृहायिनेः इदं पुष्पैः पूजयामि कुंकुमार्चना ओम जातवेदे नाम सोमरादिः ओम हिरण्यवर्णां हरिणीं ओमिर्भोम्नाद्धर्वर्णां दर्शं महित्वाः उपस्थेते देवीर्यज्ञमन्नादमन्नाध्यादे आयङ्गो वृष्टिरक्रमेदसनन्माधनं पुनः इदरं च प्रयन्तुवः त्रिगं श्रद्धादविराजदेवाक्षरङ्गादिस्त्रिये प्रत्यस्य वहद्युभिः अस्यः प्राणादपानत्यञ्जरस्तिरोचनाः यज्ञन्महिषस्तुवः यत्वाः क्रुद्धः परोपमन्युः नागिरवर्त्या सुकल्भवग्ने दत्तव पुनस्योद्धीपजामसे यत्ते मन्युपरोक्तस्य पृथिवीमनुदद्धते आदित्या विश्वे तद्धेवावसवस्तदमावरणो मेधिनी देवी वसुन्धरा सुधा देवी वासुकीः ब्रह्मवर्चतविद्रोणा श्रोत्रं दिक्षुर्मनः देवी हिरण्यगर्भिणी देवी तथोदरी सत्यायने सीतः समुद्रवती सावित्री अनो देवी मत्यङ्कीः महोदरणी महोध्यतिष्ठतुः शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापिनी सरसिजैः वायुमती जलधेने श्रियं धाराजा सत्यन्तोपरिमेधिने स्वपरिदत्तङ्गाया विष्णुपत्नी महेन्द्रभीं पृथिवीं मन्दरिक्षं दत्रोढवैरिस्त्रवैश्यमानाः पुण्यगं शोकं निजमानाय कृण्वते स्योना पृथिवी भवानुक्षरानिवेशने यच्चानश्चर्म सत्वदाः अदितिर्धेव गन्धर्वा मनुष्याः पितरोस्त्रास्थेषागं सर्वभूतानाः महदामहे सावित्री गायत्री जगत्युर्वे पृथ्वी बहुला विश्वाभूताकर मागायाद सत्येति मृतेति उदिष्टः ओं प्रकृत्यै नमः ओं विकृत्यै नमः ओं विद्यायै नमः ओं सर्वमातृकायै नमः ओं सर्वमङ्गलायै नमः ओं महालक्ष्म्यै नमः ओं महाकाल्यै नमः महासरस्वत्यै नमः नानाविधपरिमलवस्त्रपुष्पाञ्जलिं समर्पयामि धूपम् धूपं वनस्पतिर्धूपैर्नानागन्धैः सुगन्धितम् आध्येयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् साध्यमेव त्रिवर्तिसंयुक्तमुण्डिना योजितं प्रियं गृहाणमङ्गलं दीपम् त्रैलोक्यं दिविरावः पत्या दीपं प्रयच्छामि देवाय परमात्मने त्राहिमां नरकाद्घोराद् दिव्यज्योतिर्नमोऽस्तुते कङ्कणमाङ्गल्यदेवतायै नमः धूपमाग्रापयामि साक्षात् दीपं सुन्दरिशयामि धूपदीपानन्तरार्थं शुद्धादिमयार्थं समर्पयामि ओं गोष्ठभोस्तुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं भक्तेन परिषिञ्चामि अमृतमस्तुः अमृतोपस्तरणमदि ओं प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा वंसमानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये उदकपानीयं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि के शुद्ध आत्मनीयार्थं समर्पयामि महामङ्गलकर्पूरनीराजनो